महाकवि कालिदास प्रणीतं रघुवंश महाकाव्यम्। अथ द्वितीयः सर्गः। मंगलाचरणम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अथ प्रजानामधिपः प्रभाते जाया प्रतिग्राहितगन्धमाल्यां वनाय पिता प्रतिबद्धवत्सां यशोधनोधेनुमृषेर्मुमोच। तस्याः कुरण्याः पवित्रपांसुम् अपांसुलानां धुरकीर्तनीया मार्गं मनुष्येश्वरधर्मपत्नी श्रुतेरिवार्थं स्मृतिरन्वगच्छत्। निवर्त्य राजा दयितां दयालुस्तां सौरभेयीमसुरभिर्यशोभिः पयोधरीभूत चतुस्समुद्रां जुगोपगौरूपधरामिवोर्वीं व्रतायतेनानुचरेण धेनोर्न्यषेधिशेषोऽप्यनुयायी वर्गः। न चान्यतस्तस्य शरीररक्षा स्ववीर्यगुप्ता हि मनोः प्रसूतिः। आस्वादवद्भिः कवलैस्तृणानां कण्डूयनैर्दंशनिवारणैश्च अव्याहतैः स्वैर्गतैः सतस्याः सम्राट् समाराधन तत्परोऽभूत्। स्थितः स्थितामोच्चलितः प्रयातां निषेदुषीमासनबन्धधीरः जलाभिलाषी जलमाददानां छायेव ताम्भूपतिरन्वगच्छत्। सन्यस्तचिह्नामपि राजलक्ष्मीं तेजो विशेषान्नुमितां दधानः। आसीदनाविष्कृतदानराजिर्अन्तर्मदावस्थ इव द्विपेन्द्रः। लताप्रतानोद्ग्रथितैः सकेशैरधेज्य धन्वा विचचार दावम्। रक्षापदेशान्मुनिहोमधेनोर्वन्यन्विनेष्वन्निव दुष्टसत्त्वान् विश्रेष्टपार्श्वानुचरस्य तस्य पार्श्वद्रुमाः पाशभृताः समस्य उदीरयामासुरिवोन्मदानाम् आलोकशब्दं वयसां विरावैः। मरुत्प्रयुक्ताश्च मरुत्सखाभं तमर्घमारादभिवर्तमानम्।
धनुर्भृतोऽप्यस्य दयाद्रभावम् आख्यातमन्तः कर्णैर्विशङ्कैः विलोकयन्त्यो वपुरापुरक्षणाम् प्रकामविस्तारफलं हरिण्यः सकेच्चकैर्मारुतपूर्णरन्ध्रैः कूजाद्भिरापादितवंशकृत्यम् शुश्रावकुञ्जेषु यशः स्वमोच्चैरुद्गीयमानं वनदेवताभिः प्रेक्तस्तुषारैर्गिरिनिर्झराणाम् अनकहाकम्पितपुष्पगन्धी तमात्पक्लान्तमनात्पत्रम् आचारपूतं पवनं सिषेवे शशामवृष्ट्यापि विनादवाग्निरासीत् विशेषाः फलपुष्पवृद्धिः ऊनं न सत्त्वेष्वधिको बबाधे तस्मिन् वने गोप्तरिगाहमानि सञ्चारपूतानि दिगन्तराणि कृत्वा दिनान्ते निलयाय गन्तुम् प्रचक्रमे पल्लवरागताम्रा प्रभा पतङ्गस्य मुनेश्च धेनुः तां देवतापित्रतिथे क्रियार्थाम् अन्वाज्ञयौ मध्यमलोकपालः बभौ च सा तेन सतां मतेन श्रद्धेव साक्षाद्विधिनोपपन्ना सपल्लवोत्तीर्णवराहयोधान्य आवासवृक्षोन्मुखबर्हिणानि ययौ मृगाद्यासितशाद्वलानि श्यामायमानानि वनानि पश्यन् आपेन भारद्वहनप्रयत्नात् गृष्टिर्गुरुत्वाद्वपुषो नरेन्द्रः उभावलञ्च क्रतुरञ्चिताभ्याम् तपोवनावृत्तिपथं गताभ्याम् वसिष्ठधेनोरनुयायिनं तम् आवर्तमानं वनितावनान्तात् पपौ निमेषालसपाक्ष्मपङ्क्तिर् उपोषिताभ्यामिव लोचनाभ्याम् पुरस्कृता वर्त्मनि पार्थिवेन प्रत्युत्गता पार्थिवधर्मपत्न्या तदन्तरे सा विरराजधेनुर्दिनाक्षपामाध्यगते वसन्ध्या प्रदक्षिणीकृत्य पयस्विनीं तां सुदक्षिणा साक्षतपात्रहस्ता प्रणम्य चानर्च विशालमास्याः
शृङ्गान्तरं द्वारमिवार्थसिद्धेः वत्सोत्सुकापेस्तिमिताः सपर्यां प्रत्यग्रहीत्सेति ननन्दतुस्तौ भक्त्योपपन्नेषु हि तद्विधानां प्रसादचिह्नानि पुरः फलानि गुरोः सदारस्य निपेड्य पादौ समाप्य सान्ध्यं च विधिं दिलीप दोहावसाने पुनरेव दोग्ध्रिं भेजे भुजोच्छिन्नरिपुर्निषण्णां तामन्ति कन्यास्तबले प्रदीपाम् अन्वास्य गोप्ता गृहिणी सहायः क्रमेण सुप्तां मनुसंविवेश सुप्तास्थितां प्रातरनोदतिष्ठत् इत्थं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः सप्तव्यतीयोस्त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य अन्येद्युरात्मानुचरस्य भावं जिज्ञासमानां मुनिहोमधेनुः गङ्गाप्रपातान्वविरूढशष्पं गौरी गुरोर्ग्रहवर्मा विवेश सा दुष्प्रधर्षा मनसापि स्त्रैरित्यात्रिशोभा प्रहिते क्षणेन अलक्षिताभ्युत्पतनो नृपेण प्रसह्य सिंहः किलितां चकर्ष तदीयमाक्रन्दितमार्तसाधोर्गुहानिबद्धा प्रतिशब्ददीर्घम् रश्मिष्विवादाय नगेन्द्रसक्तां निवर्तयामास नृपस्य दृष्टिं सपाटलायां गवितस्थिवांसं धनुर्धरः केसरिणं ददर्श अधीत्यकायामिव धातुमय्यां लोध्राद्रुमं सानुमतः प्रफुल्लम् ततो मृगेन्द्रस्य मृगेन्द्रगामी वधाय वध्यस्य शरं शरण्यः जाताभिषङ्गो नृपतेर्निषङ्गात् उद्धर्तुमैच्छत् प्रसभोद्धृतारिः वामीतरस्तस्य करः प्रहर्तुर्नखप्रभाभूषितकङ्कपत्रे सक्ताङ्गुलिः सायकपुङ्ख एव चित्रार्पितारम्भ इवावतस्थे बाहुप्रतिष्ठं भविवृद्धमन्युरभ्यर्णमागस्कृतमस्पृशद्भिः राजा स्वतेजोभिर्दः यतान्तर्भोगीव मन्त्रौ शधिरुद्धरद्भिः
समर्थवीर्यः तमार्यगृह्यं निगृहीतधेनुर्मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितमात्मवृत्तौ सिंहारुसत्वं निजगाद सिंहः अलं महीपाल तवाश्रमेण प्रयोक्तमप्यस्त्रमितो वृथा स्यात् न पादपोन्मूलशक्तिरंहः शीलोच्यते मूर्च्छति मारुतस्य कैलासगौरं वृषमारुरुक्षः पादार्पणानुग्रहपूतपृष्ठम् अवेहिमां किङ्करमाष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम् अमुं पुरः पश्यसि देवदारुं पुत्रे कृतोऽसौ वृषभध्वजेन यो हेमकुम्भस्तननिःसृतानां स्कन्दस्य मातुः पयसां रसज्ञः कण्डूयमानेन कटं कदाचित् वन्यद्वीपेनोन्मथितः त्वगस्य अथैनमद्रिस्तनया शुशोच सेनान्यमालीढमिवासुरास्त्रैः तदा प्रभृत्येव वनद्वीपानां त्रासार्थमस्मिन्नहमत्रिकुक्षौ व्यापारितः शूलभृता विधाय सिंहत्वमङ्कागतसत्त्ववृत्तिः तस्यालमीषाक्षुधितस्य तृप्त्यै प्रदिष्टकाला परमेश्वरेण उपस्थिता शोणितपारिणामे सुरद्विषश्चान्द्रमसि सुधेव सत्वं निवर्तस्व विहाय लज्जां गुरोर्भवान् दर्शितशिष्यभक्तिः शस्त्रेण रक्ष्यं यद् शक्य रक्ष्यं न तत्यशः शस्त्रभृतां क्षिणोति इति प्रगल्भं पुरुषाधिराजो मृगाधिराजस्य वचो निशम्य प्रत्याहतास्त्रो गिरिशाप्रभावात् आत्मन्यवज्ञां शिथिलीचकार प्रत्यब्रवीच्चैनमिषो प्रयोगे तत्पूर्वभङ्गे वितथा प्रयत्नः जडीकृतस्त्र्यम्बकवीक्षणेन वज्रं मुमुक्षन्निव वज्रपाणिः संरुद्धचेष्टास्य मृगेन्द्रकामं हास्यं वचस्तद्यदहं विवक्षुः अन्तर्गतं प्राणभृतां हि वेद सर्वं भवान् भावमतोऽभिधास्ये मान्यः समे स्थावरजङ्गमस्य
इति प्रत्यवहार हेतुः गुरोरपीदं धनमाहिताग्नेर्नश्यत् पुरस्तादनुपेक्षणीयम् सत्वं मदीयेन शरीरवृत्तिं देहेन निर्वर्तयितुं प्रसीद दिनावसानोत्सुकबालवत्सा विसृज्यतां धेनुरियं महर्षेः अथान्धकारं गिरिगह्वराणां दंष्ट्रामयूखैः शकलानि कुर्वन् भूयः सभूतेश्वर पार्श्ववर्ती किञ्चिद्विहस्यार्थपतिं बभाषे एकात् पत्रं जगतः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोर्बहुहातुमिच्छन् विचारमूढः प्रतिभासि मे त्वं भूतानुकम्पा तव चेदियं गौः एका भवेत् स्वस्तिमती त्वदन्ते जीवन् पुनः शाश्वतोपप्लवेभ्यः प्रजाः प्रजानाथ पितेव पासि अथैकधेनोरपराधचण्डात् गुरोः कृशानो प्रतिमाद्विभेषि शक्यो समन्योर्भवता विनेतुं गाः कोटिशः स्पर्शयता घटोऽग्निः तत्र क्षकल्याणपरम्पराणां भोक्तारमूर्जस्वलमात्मदेहम् महीतलस्पर्शनमात्रभिन्ना मृद्धं हि राज्यं पदमैन्द्रमाहुः एतावदुक्ते विरते मृगेन्द्रे प्रतेस्वनेनास्य गुहागतेन शिलोच्चयोपेक्षितिपालमोच्चैः प्रीत्या तमेवार्थमभाषतेव निशम्य देवानुचरस्य वाचं मनुष्यदेवः पुनरप्युवाच धेन्वा तदध्यासितकातराक्ष्या निरीक्षमाणः सुतरां दयालुः क्षतात् किल त्रायत इत्युदग्रः क्षत्रस्य शब्दो भुवनेषु रूढः राजेन किं तद्विपरीतवृत्तेः प्राणैरुपक्रोशमलीमसैर्वा कथं नु शक्यो नुनयो महर्षेर्विश्राणनाच्चान्यपयस्विनीनाम् इमामनूनान् सुरभेरवेहि रुद्रौजसात्तो प्रहृतं त्वयास्याम् सेयं स्वदेहार्पणनिष्क्रयेण न्याय्या मया मोचयितुं भवतः न पारणा स्याद्विहता तवै
भवेदलुप्तश्च मुनेः क्रियार्थः भवानपीदं परवानवैति महान् हि यत्नस्तव देवदारौ स्थातुं नियोक्तुर्न हि शक्यमग्रे विनाश्य रक्ष्यं स्वयमक्षतेन किमप्यहिंस्यस्तव चेन्मतोऽहं यशः शरीरे भव मे दयालुः एकान्तविद्वंसिषु मद्विधानां पिण्डेष्वनास्था खलु भौतिकेषु सम्बन्धमाभाषणपूर्वमाहुर्वृत्तः सनौ सङ्गतयोर्वनान्ते तद्भूतनाथानुगनार्हसि त्वं सम्बन्धिनो मे प्रणयं विहन्तुं तथेति गामोक्तवते दिलीपः सद्यः प्रतिष्ठं भविमुक्तबाहुः सन्न्यस्तशस्त्रो हरये स्वदेहम् उपानयत्पिण्डमिवामिषस्य तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः सिंहनिपातमुग्रम् अवाङ्मुखस्योपरि पुष्पवृष्टिः पपात विद्याधरहस्तमुक्ता उत्तिष्ठ वत्सेत्यमृतायमानं वचो निशम्योत्थितमोत्थितः सन् ददर्श राजा जननीमिव स्वां ग्रामाग्रतः प्रस्त्रविणीं नृसिंहं तं विस्मितं धेनुरुवाच साधो मायां मयोद्भाव्य परीक्षितोऽसि ऋषिप्रभावान् मयिनान्तकोऽपि प्रभुः प्रहर्तुं किमुतान्यहिस्त्राः भक्त्या गुरौ मयि अनुकम्पया च प्रीतास्मि ते पुत्रवरं वृणीष्व न केवलानां पयसां प्रसूति मवेहि मां कामदुधां प्रसन्नां ततः समानीय समानितार्थी हस्तौ स्वहस्तार्चितवीरशब्दः वंशस्य कर्तारमनन्तकीर्तिं सुदक्षिणायां तनयं ययाचे सन्तानकामाय तथेति कामं राज्ञे प्रतिश्रुत्य पयस्विनी सा दग्ध्वा पयः पात्रपुटे मदीयं पुत्रोपभुङ्क्ष्वेति तमादिदेश वत्सस्य होमार्थविधेश्च शेषा मृषेरनुज्ञामधिगम्य मातः औदास्यमिच्छामि तवोपभोक्तुं षष्ठांशमुर्व्या इव रक्षितायाः
इत्थं क्षितीशेन वसिष्ठधेनुर्विज्ञापिता प्रीततरा बभूव तदन्विता हैमवताच्च कुक्षेः प्रत्याययावाश्रममाश्रमेण तस्याः प्रसन्नेन्दुमुखः प्रसादं गुरुर्नृपाणां गुरवे निवेद्य प्रहर्षचिह्नानुमितं प्रियायै शशंस वाचा पुनरुक्तयेव सा नन्दिनीस्तन्यमनिन्दितात्मा सत्वत्सलो वात्सहुतावशेषम् पपौ वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यशोमूर्तमिवातितृष्णः प्रातर्यथोक्ता व्रतपारणान्ते प्रास्थानिकं स्वास्त्ययनं प्रयुज्य तौ दम्पती स्वां प्रतिराजधानीं प्रस्थापयामास वशी वसिष्ठः प्रदक्षिणीकृत्य हुतं हुताशम् अनन्तरं भर्तुररुन्धतीं च धेनुं सवत्सां च नृपः प्रतस्थे सन्मङ्गलोदग्रतरप्रभावः श्रोत्राभिरामध्वनिना रथेन सधर्मपत्नी सहितः सहिष्णुः यया वनुद्घात सुखेन मार्गम् स्वेनेव पूर्णेन मनोरथेन तमाहितोत्सुक्यमदर्शनेन प्रजाः प्रजार्थव्रतकर्षिताङ्गम् नेत्रैः पपुस्त्रीप्तिमनाप्नुवद्भिर्नवोदयं नाथमिवौषधीनाम् पुरन्दरश्रीः पुरमुत्पताकम् प्रवेश्य पौरैरभिनन्द्यमानः भुजे भुजङ्गेन्द्रसमानसारे भूयः स भूमेर्धुर्मास सञ्जय अथ नयनसमुत्थं ज्योतिरत्रेरिवद्योः सुरसरिदिवतेजो वह्निनिष्ठ्योत्तमैशम् नरपतिकुलभूत्यै गर्भमाधत्तराज्ञे गुरुभिरभिनिवेष्टं लोकपालानुभावैः इति द्वितीयः सर्गः।